श्रीमन्नारायणीयं दशकं 58 दावाग्निमोक्षः ऋतुवर्णनं च त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथनसविलम्बे धेनवस्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषी काक्यमीशां बभूवुः अनधिगतनिदाघ क्रौर्यवृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मताप प्रसरविसरदम्भ स्याकुलास्तम्भमापुः तदनु सहसहायैर्दूरमन्विष्य शौरे गलितसरणिमुञ्जा रण्यसञ्जातखेदम् पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवती सर्वतोऽग्निर्जृम्भे सकलहरितिदीप्ते घोरभाङ्कारभीमे शिखिनि विहतमार्गा अर्धदग्धा इवार्ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वनु दवदहनोऽसौ कुत्र मुञ्जाटवीसा सपदि ववृतिरेते हन्तबाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरपाटलादि प्रसवनिकरमात्र ग्राह्यघर्मानुभावे त्वयि विमुखमिवोच्चैः तापभारं वहन्तं तव भजन वदन्तः पङ्कमुच्चोषयन्तम् तव भुजवदुदञ्चत् भूरितेजप्रवाहं तपसमयमनैषीः यामुनेषु स्थलेषु तदनु जलदजालैः त्वद्वपुस्तुल्यभाभिः विकसदमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका काकुभिस्तोत्रकारी स्फुटकुटजकदम्ब स्तोमपुष्पाञ्जलिं च प्रविददनुभेजे देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् नारायण अखिलगुरो भगवान् नमस्ते।